व्यवहार के चंद्रमान्य से प्रोवास चम्मचरण नाम तीसरी इस्वाब सोना मसम्मचरे तक्षिणाइनी सरदर्दु कार्तिकमासे शुक्लाभक्षे विद्यां द्वास द्वास रहा ग्रस्फतिवासरे सुबा विशाखा नक्षत्रा आयुष मानियोगा बालवा करना एवं गुना विशेष ना विशेषता याम सुभातीतो ममा भारत ఉమర్ షేక్ ధర్మపత్ని హుఖ్ నామేయత్ని రజీనానామే పొందిత్రోద్వేలూరు వెంకటభాస్కర నామేయర్ని వెంకట సత్యనామదేవీ ఆంజనేయ పవన్ కుమార్ శర్మ ధర్మపత్ని నామేయర్మపత్ని శ్యామలానామదేవీ సకటుంబ కౌశికగోత్రోద్భవస్ లక్ష్మీ లక్కరాజు నక్షత్రో ఉత్తరఫల్గొని దుర్వాస మహర్షి దివ్య అఖిల ఆశ్లేషనక్షత్రం కర్కాటక నాగుల గోత్రం గోత్రం కృష్ణ రమాదేవినామదేయోత్రం కృష్ణశిధి శ్రవనక్షత్రం వాసవి అన్నపూర్ణ శతబిషానక్షత్రం సాయి పృథ్వీనా ఘనిష్టానక్షత్రం అనఘ కేతన పునర్వసునక్షత్రం సకటుంబస్ సపరివరస్ క్షేమస్థైరైర్ైవీరారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం

ओं दशपूर्णमात्म मध्यमा ओं चातुर्मास्यात्मने मध्यमाभ्या नम ओं निरूढ़शुबंधात्मने अनाभ्या नम ओं ज्योतिषात्मने कनिष्ठाभ्याम क्रवात्म करतकृष्टाभ्या नम

అస్తోకావృతమే గమేషమ రుద్రాను వాదం విప్రో విశించేచ్ం బ్రహ్మాండ వ్యాప్తే మను కదా కలితశశాశ్చకస్ రుద్రాక్షమాశశంభవా మూర్తిభేద రుద్రా శ్రీరుద్ర సూక్త ప్రకటి భవాన ప్రయచ్చంత సౌక్యం ॐ गणाना अन्त्वा गणपतिं भवामहे कविङ्कवीणामुस्तुं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पता न शुवन्नो निधिसीदसाधनं श्रीमहागणपतये नमः ॐ शञ्च मे वयश्च मे प्रियं च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भयश्च मे द्रविणञ्च मे यन्ताच मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे नात्रंच मैं सोच मैं प्रसोच मैं सीरंच मैं लयच मरुदंच मैं मृदंच मैं लक्ष्मंच मैं नामयच मैं ओम शांति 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 ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवा रुदो नमः नमस्ते अस्तु धन्मने बाहुभ्यामुतते नमः यात इषु शिवतमा शिवं बभूव धनुः शिवा शरव्या यातवतया नो रुद्रमुदया या ते रुद्रशिवातनुरघोरापापकाशिनी तया तस्तनु वा शन्तमया गिरिशन्ताभिजागतिः यामिशुं गिरिशन्त हस्तेऽभिषस्तवे शिवाङ्गिरित्कृतां गुरुमाहि पुंसीः पुरुषं जगते इदेन वचतात् प्राच्छावधावसि यथा न सर्वमि जगदक्ष्मकुम् सुमना असत् वक्ता प्रथमो दैव्यो विषके तहे गुश्च सर्वा आम् जम्भयन् सर्वा आश्रया मृधान्यः सव्योत्ताम्रो अरुण उत बभ्रुस्वमङ्गलः ये चेमाकुम् रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशाकुम् येण हीमहे असव्योपसर्पति नीलग्रीवो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उतैनम् विश्वा भूतानि सदृष्टो मृडयातिरः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे हे अथो ये अस्य सत्त्वा नोऽहं तेभ्यो करन्नमः प्रमुञ्चधन्वनत्वमुभयोरात्तियोर्जाम् याश्च ते हस्तै शवः पराता भगवोप अवतत्यधनुस्त्वकुं सहस्राक्षसते शुधे निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव विद्यम् दनुः विशल्यो बाणभागुम् उता अनेशन्नस्येशव आभुरस्य निषङ्गतिः या ते हेतिर्मीढुष्टमहस्ते बभूवते ननुः तया स्मान् विश्वतस्त्वम इक्ष्मया नमस्ते अस्त्वायुधाया न तताय उभाभ्यामुखने नमो बाहुभ्यां तव धन्वने परिजे धन्वनो हेतिरस्मान्नक्तु विश्वतः अथो युधिस्तवारे अस्मन्निधे हितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरांतकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमस्ते अस्तु भगवत विश्वेश्वराय महादेवाय प्रेमकाय त्रिपुरां तकाय कालाग्निरुद्राय कालाय कालाद्राय नीलकृत सर्वेराय सदाशिवाय श्रीमन्महादेवाय महादेवाय नमस्ते त्वं भगवान विश्वेश्वराय महादेवायत्रिम मकाय त्रिपुरान्तकाय त्रिकाय दिगलाय कालाय कालज्ञि रुद्राय दीन कंठाय मुद्यंद्याय सर्वे त्वराय सनाथाय श्रीमन् महादेवाय नमः नमो हिरण्यवाहवेसेनान्ये दिशां शतये नमो नमो वृक्षेर्थो हनिकेशेम धृपशोराम् पदये नमो नमस्स्स्मिंजराय तुशीपतेपतेनां படகேண மூலமோ பம்முஷா சிந்தாதின படகேண மூலமோ ஹரி கேசாயம் படகேண மூலமோ பிஹேத்தை ஜக்தம் படகேன மூலமோ ருதிரா க்ஷேம் படகேன மூலமோ ரூபாய் மதம் पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतयेन नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनाम् पतये नमः